कलाभ्यां चूडालङ्कृतशशिकलाभ्यां निजतपः फलाभ्यां भक्तेषु प्रकटितफलाभ्यां भवतु मे। शिवाभ्यामस्तोकत्रिभुवनशिवाभ्यां हृदि पुनर्भवाभ्याम् आनन्दस्फुरदनुभवाभ्यां नतिरियम्। गळन्ति शम्भो त्वच्चरितसरिथः किल्बिषरजो दळन्ति धीकुल्या सरणिषु पतन्ति विजयताम्। दिशन्ति संसारभ्रमणपरितापोपशमनम् वसन्ति मच्चेतो हृदभुवि शिवानन्दलहरी। त्रयीवेद्यं हृद्यं त्रिपुरहरमाद्यं त्रिनयनं जटाभारोदारं चलदुरगहारं मृगधरं महादेवं देवं मयि सदयभावं पशुपतिं चिदालम्बं साम्बं शिवमतिविडम्बं हृदि भजे। सहस्रं वर्तन्ते जगति विबुधा क्षुद्रफलदा न मन्ये स्वप्ने वा तदनुसरणं तत्कृतफलम्। हरिब्रह्मादीनामपि निकटभाजामसुलभं चिरं याचे शम्भो शिव तव पदाम्भोजभजनम्। स्मृतौ शास्त्रे वैद्ये शकुनकवितागानफणितौ पुराणे मन्त्रे वा स्तुतिनटनहास्येष्वचतुरः कथं राज्ञां प्रीतिर्भवति मयि कोऽहं पशुपते। पशुं मां सर्वज्ञ प्रथितकृपया पालय विभो। घटो वा मृत्पिण्डो वाप्यणुरपि च धूमोऽग्निरचलः पटो वा तन्तुर्वा परिहरति किं घोरशमनम्। वृथा कण्ठक्षोभं वहसि तरसा तर्कवचसा पदाम्भोजं शम्भोर्भज परमसौख्यं व्रजसुधीः। मनस्ते पादाब्जे निवसतु वचस्तोत्रफणितौ करश्चाभ्यर्चायां श्रुतिरपि कथाकर्णनविधौ। तव ध्याने बुद्धिर्नयनयुगलं मूर्तिविभवे परग्रन्थान् कैर्वा परमशिव जाने परमतः। यथा बुद्धिः शुक्तौ रजतमिति काचाश्मनिमणिः जले पैष्टे क्षीरं भवति मृगतृष्णासु सलिलं तथा देवभ्रान्त्या भजति भवदन्यं जडजनो। महादेवेशं त्वां मनसि च न मत्वा पशुपते। गभीरे कासारे विशति विजने घोरविपिने विशाले शैले च भ्रमति कुसुमार्थं जडमतिः। समर्प्यैकं चेतः सरसिजमुमानाथ भवते सुखेनावस्थातुं जन इह न जानाति किमहो। नरत्वं देवत्वं नगवनमृगत्वं मशकता पशुत्वं कीटत्वं भवतु विहगत्वादिजननं। सदा त्वत्पादाब्जस्मरणपरमानन्दलहरी विहारासक्तं चेद्हृदयमिह किं तेन वपुषा।